यस्ते मन्यापि सत्त्वस्य सायकसः ओजः पुष्यति विश्वमानिषक् साह्यामदा समार्यन्तया युना सहस्रतेन सहसा सहस्रता मन्युरिन्द्रा मन्युरेपासदेवो मन्युर्होता वरुणो जातवेदाः मन्यो विष ईळते मानुषीर्या पाहिना मन्या तपसा सतोषाः अभीहि मन्या तपसस्तवीयां तपसा जुजा विधिः शत्रून् अमित्रः वृत्रः दस्युहा च विश्वापसून्यापरात्तन्नः त्वं हि मन्या अभिभूत्योजास्त्वयम्भोर्भामा अभिमादिशः विश्वदर्शनिः सहुरिः सह वानस्मास्वोजः पृतनासु देहि अभागस्सन्नभपरेतो अस्मितभक्रत्वादभिषश्च प्रदेतः तन्त्वा मन्नाक्रतुज्जहीलाहं स्वातनोर्बलदेयायमेहि अयन्ते अस्त्युपमेह्यर्वान् प्रतीति।